ॐ श्री श्रीदत्ताय नमः ॐ देव देवदत्ताय नमः ॐ ब्रह्म ब्रह्मदत्ताय नमः ॐ विष्णु विष्णुदत्ताय नमः ॐ शिव शिवदत्ताय नमः ॐ अत्रि अत्रिदत्ताय नमः ॐ आत्रेयाय नमः ॐ अत्रिवरताय नमः ॐ अनसूयाय नमः ॐ अनसूयासुनावे नमः ॐ अवधूताय नमः ॐ धर्माय नमः ॐ धर्मपरायणाय नमः ॐ धर्मपतये नमः ॐ सिद्धाय नमः ॐ सिद्धिदाय नमः ॐ सिद्धिपतये नमः ॐ सिद्धसेविताय नमः ॐ गुरुवे नमः ॐ गुरुगम्याय नमः ॐ गुरुगुरुताराय नमः ॐ गरिष्ठाय नमः ॐ वरिष्ठाय नमः ॐ महिषाय नमः ॐ महात्मने नमः ॐ योगाय नमः ॐ योगगम्याय नमः ॐ योगादेशकराय नमः ॐ योगपतये नमः ॐ योगीशाय नमः ॐ योगाधीशाय नमः ॐ योगपरायणाय नमः ॐ योगीध्येयाङ्गुपङ्कजाय नमः ॐ दिगम्बराय नमः ॐ दिव्यम्बराय नमः ॐ पीताम्बराय नमः ॐ श्वेताम्बराय नमः ॐ चित्राम्बराय नमः ॐ बलाय नमः ॐ बलवीर्यय नमः ॐ कुमाराय नमः ॐ किशोराय नमः ॐ कन्दर्पमोहानाय नमः ॐ अर्धाङ्गलिङ्गानाय नमः ॐ सुरगाय नमः ॐ विरागाय नमः ॐ वितरागाय नमः ॐ अमृतवर्षिणे नमः ॐ उग्राय नमः ॐ अनुग्रहरूपाय नमः ॐ स्थविराय नमः ॐ स्थाव्यसे नमः ॐ शान्ताय नमः ॐ अघोराय नमः ॐ गूढाय नमः ॐ उरेते नमः ॐ ऐकवक्त्रराय नमः ॐ अनेकवराय नमः ॐ धविनेत्राय नमः ॐ त्रिनेत्राय नमः ॐ त्रिभुजाय नमः ॐ षड्भुजाय नमः ॐ अक्षमालिने नमः ॐ कमण्डलधारिणे नमः ॐ शूले नमः ॐ दमरुधारिणे नमः ॐ शङ्खिने नमः ॐ गदिने नमः ॐ मुनये नमः ॐ मौनिने नमः ॐ श्रीविरूपाय नमः ॐ सर्वरूपाय नमः ॐ सहस्रशिर्षे नमः ॐ सहस्राक्षाय नमः ॐ सहस्रभावे नमः ॐ सहस्रायुधाय नमः ॐ सहस्रपादाय नमः ॐ सहस्रपद्मार्चिताय नमः ॐ पद्महस्ताय नमः ॐ पद्मपादाय नमः ॐ पद्मनाभाय नमः ॐ पद्ममानिने नमः ॐ पद्मगर्भाक्षाय नमः ॐ पद्माकिञ्जलकवर्चसे नमः ॐ ज्ञानिने नमः ॐ ज्ञानगम्याय नमः ॐ ज्ञानविज्ञानमूर्ति नमः ॐ ध्यानिने नमः ॐ ध्याननिष्ठाय नमः ॐ ध्यानसीमितमूर्ति नमः ॐ दुरितसरिताङ्गाय नमः ॐ चन्दानदीप्तमूर्तये नमः ॐ भस्मोद्धुरितदेहाय नमः ॐ दिव्यगन्धानुलापिने नमः ॐ प्रसन्नाय नमः ॐ प्रमत्तय नमः ॐ प्रकष्टार्थप्रदाय नमः ॐ अष्टश्वर्यप्रदाय नमः ॐ वरदाय नमः ॐ वाग्यसे नमः ॐ ब्रह्मणे नमः ॐ ब्रह्मरूपाय नमः ॐ विष्णुवे नमः ॐ विश्वरूपिणे नमः ॐ शङ्कराय नमः ॐ आत्मने नमः ॐ अन्तरात्माने नमः ॐ परमात्मने नमः कृपया वीडि आवड्यास वीडियो लैक् शेर तस्य चनल नक्की करा